कराविव शरीरस्य नेत्रयोरिव पक्ष्मणि अविचार्य प्रियं कुर्यात् तन्मित्रं मित्रमुच्यते। अन्वयः शरीरस्य करौ इव नेत्रयोः पक्ष्मणि इव यत् मित्रम् अविचार्य प्रियं कुर्यात् तत् मित्रं मित्रमुच्यते। आशयः देहस्य कृते करौ नयनयोः कृते पक्ष्मणी च यथा झटित्येव प्रयोजनं कुरुतः तथा यः अविचार्य अस्मभ्यं साहाय्यं करोति स एव उत्तमसुहृत्। पदच्छेदः कराविव करौ अधिकम् इव नेत्रयोरिव नेत्रयोः अधिकम् इव।